जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचंद्र परब्रह्मणे नमः। सर्गः 54 श्लोक नंबर 1। अथ चतुःपञ्चाशः सर्गः। वीक्षमाणस्ततो लङ्कां कपिः कृतमनोरथः वर्धमानसमुत्साहः कार्यशेषमचिन्तयत्। किं नु खल्ववशिष्टं मे कर्तव्यमिह साम्प्रतं येदेषां रक्षसां भूयः सन्तापजननं भवेत्। वनं तावत् प्रमथितं प्रकृष्टा राक्षसा हताः बलैकदेशः क्षपितः शेषं दुर्गविनाशनम्। दुर्गे विनाशिते कर्म भवेत् सुखपरिश्रमम् अल्पयत्नेन कार्येऽस्मिन् मम स्यात् सफलश्रमः। यो ह्ययं मम लाङ्गूले दीप्यते हव्यवाहनः अस्य सन्तर्पणं न्याय्यं कर्तुमेभिर्गृहोत्तमैः। ततः प्रदीप्तलाङ्गूलस्सविद्युद्दिवतो यदः भवनाग्रेषु लङ्काया विचचार महाकपिः। गृहाद् गृहं राक्षसानामुद्यानानि च वानरः वीक्षमाणो ह्यसन्त्रस्तः प्रासादांश्च चचारसः। अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम् अग्निं तत्र विनिक्षिप्य श्वसनेन समो बली। ततोऽन्यत्पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् मुमोच हनुमानग्निं कालानलशिखोपमम्। वज्रदंष्ट्रस्य च तथा पुप्लुवे स महाकपिः शुकस्य च महातेजास् सारणस्य च धीमतः। तथा चेन्द्रजितो वेश्म ददाह हरियूथपः जम्बुमाले सुमालेश्च ददाह भवनं ततः। रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च प्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः। युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः विद्युज्जिह्वस्य घोरस्य तथा हस्तिमुखस्य च करालस्य विशालस्य शोणिताक्षस्य चैव हि कुम्भकर्णस्य भवनं मकराक्षस्य चैव हि नरान्तकस्य कुम्भस्य निकुम्भस्य दुरात्मनः यज्ञशत्रोश्च भवनं ब्रह्मशत्रोस्तथैव च। वर्जयित्वा महातेजा विभीषणगृहं प्रति क्रममाणः क्रमेणैव ददाह हरिपुङ्गवः। तेषु तेषु महार्हेषु भवनेषु महायशाः गृहेष्वृद्धिमतामृद्धिं ददाह कपिकुञ्जरः। सर्वेषां समतिक्रम्य राक्षसेन्द्रस्य वीर्यवान् आससादाथ लक्ष्मीवान् रावणस्य निवेशनम्। ततस्तस्मिन् गृहे मुख्ये नानारत्नविभूषिते मेरुमन्दरसङ्काशे नानामङ्गलशोभिते प्रदीप्तमग्निमुत्सृज्य लाङ्गूलाग्रे प्रतिष्ठितम् ननाद हनुमान् वीरो युगान्तजलदो यथा। श्वसनेन च संयोगादतिवेगो महाबलः कालाग्निरिव जज्वाल प्रावर्धत हुताशनः। प्रदीप्तमग्निं पवनस्तेषु वेश्मसु चारयन् तानि काञ्चन जालानि
मुक्तामणिमयानि च भवनानि व्यशीर्यन्त रत्नवन्ति महान्ति च तानि भग्नविमानानि निपेतुर्वसुधातले भवनानीव सिद्धानामम्बरात् पुण्यसंशये सञ्जज्ञे तु मूलः शब्दो राक्षसानां प्रधावताम् स्वे स्वे गृहपरित्राणे भग्नोत्साहोज्झितश्रियां नूनमेषोऽग्निरायातः कपिरूपेण हायिति क्रन्दन्त्यः सहसा पेतुस्तनन्धयधरा स्त्रियः काश्चिदग्निपरीताङ्ग्यो हर्म्येभ्यो मुक्तमूर्धजाः पतन्त्यो रेजिरेभ्रेभ्यः सौदामन्य इवाम्बरात् वज्रविद्रुमवैदूर्यमुक्ता रजतसंहतान् विचित्रान् भवनात् धातून् स्यान्दमानान् ददर्श सः नाग्निस्तृप्यति काष्ठानां तृणानां च यथा तथा हनूमान् राक्षसेन्द्राणां वधे किञ्चिन्न तृप्यति न हनूमद्विषस्तानां राक्षसानां वसुन्धरा हनूमता वेगवता वानरेण महात्मना लङ्कापुरं प्रदग्धं तद् रुद्रेण त्रिपुरं यथा ततः स लङ्कापुरपर्वताग्रे समुत्थितो भीमपराक्रमोऽग्निः प्रसार्य चूडावलयं प्रदीप्तः हनूमता वेगवतोपसृष्टः युगान्तकालानलतुल्यरूपः समारुतोऽग्निर्ववृधे दिवस्पृक् विधूमरश्मिर्भवनेषु सक्तः रक्षःशरीराज्यसमर्पितार्चिः आदित्यकोटिसदृशः सुतेजाः लङ्कां समस्तां परिवार्य तिष्ठन् शब्दैरनेकैरशनिः प्ररूढैः विन्दन्निवाण्डं प्रबभौ महाग्निः तत्राम्बरादग्निरतिप्रवृद्धः प्रोक्षप्रभः किंशुकपुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलाभाः प्रचकाशिरेभ्राः वज्रीमहेन्द्रस्त्रिदशेश्वरो वा साक्षाद्यमो वा वरुणो नीलो वा रौद्रोऽग्निरर्को धनदश्च सोमः न वानरोऽयं स्वयमेव कालः किं ब्रह्मणः सर्वपितामहस्य लोकस्य धातुश्चतुराननस्य इहागतो वानररूपधारी रक्षोपसंहारकरः प्रकोपः किं वैष्णवं वा कपिरूपमेत्य रक्षो विनाशाय परं सुतेजः अचिन्त्यमक्तव्यमनन्तमेकं स्वमायया साम्प्रतमागतं वा इत्येवमूचुर्बहवो विशिष्टाः रक्षो गणास्तत्र समेत्य सर्वे सप्राणिसङ्घां सगृहां सवृक्षां दग्धां पुरीं तां सहसा समीक्ष्य ततस्तु लङ्का सहसा प्रदग्धा स राक्षसा साश्वरथा सनागा सपक्षिसङ्घा समृगा सवृक्षा रुरोददीना तुमुलं सशब्दम् आतातः पुत्रककान्तमित्र आजीवितेषाङ्गहतं सुपुण्यं रक्षोभिरेवं बहुधा ब्रुवद्भिः शब्दः कृतो घोरतरः सुभीमः हुताशनज्वालसमावृता सा हतप्रवीरा परिवृत्तयोधा हनूमतः क्रोधबलाभिभूताः बभूव शापोपहतेव लङ्का ससम्भ्रमं त्रस्तविषण्णराक्षसां समुज्ज्वलज्वालहुताशनाङ्कितां
ददर्श लङ्कां हनुमान् महामनाः स्वयंभुरोषोपहतामिवावनिम् भङ्क्त्वा वनं पादपरत्नसङ्कुलं हत्वा तु रक्षांसि महान्ति संयुगे दग्ध्वा पुरीं तां गृहरत्नमालिनीं तस्थौ हनूमान् पवनात्मजः कपिः स राक्षसांस्तान् सुबहूंश्च हत्वा वनं च भङ्क्त्वा बहुपादपं तद् विसृज्य रक्षो भवनेषु चाग्निं जगाम रामं मनसा महात्मा ततस्तु तं वानरवीरमुख्यं महाबलं मारुततुल्यवेगं महामतिं वायुसुतं वरिष्ठं प्रतुष्टुवुर्देवगणाश्च सर्वे देवाश्च सर्वे मुनिपुङ्गवाश्च गन्धर्वविद्याधरपन्नगाश्च भूतानि सर्वाणि महान्ति तत्र जग्मुः परां प्रीतिमतुल्यरूपां भङ्क्त्वा वनं महातेजा हत्वा रक्षांसि संयुगे दग्ध्वा लङ्कापुरीं भीमां रराजस महाकपिः गृहाग्रे शृङ्गाग्रतले विचित्रे प्रतिष्ठितो वानरराजसिंहः प्रदीप्तलाङ्गूलकृतार्चिमाली व्यराजतादित्य इवार्चिमाली लङ्कां समस्तां सम्पीड्य लाङ्गूलाग्निं महाकपिः निर्वापयामास तदा समुद्रे हरिपुङ्गवः ततो देवाः गन्धर्वाः सिद्धाश्च परमर्षयः दृष्ट्वा लङ्कां प्रदग्धां तां विस्मयं परमं गताः तं दृष्ट्वा वानरश्रेष्ठं हनूमन्तं महाकपिं कालाग्निरिति सञ्चिन्त्य सर्वभूतानि तत्प्रसुः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 54 सर्गः जानकीकान्तस्मरणं जय जय राम राम।